बन्दिन्यादि समन्वितायै नमः समन्वितायै नमः बन्दिन्यादि समन्वितायै नमः बन्दिन्यादि समन्वितायै नमः दध्यन्नासक्त हृदयायै नमः हृदयायै नमः दध्यन्नासक्त हृदयायै नमः दध्यन्नासक्त हृदयायै नमः काकिनीरूप धारिण्यै नमः धारिण्यै नमः काकिनीरूपधारिण्यै नमः काकिनीरूपधारिण्यै नमः मूलाधार अम्बुजा रुडायै नमः रुडायै नमः मूलाधाराम्बुजारुडायै नमः मूलाधाराम्बुजारुडायै नमः पञ्चवक्त्रायै नमः वक्त्रायै नमः पञ्चवक्त्रायै नमः पञ्चवक्त्रायै नमः अस्ति संस्थितायै नमः संस्थितायै नमः अस्ति संस्थितायै नमः अस्ति संस्थितायै नमः अंकुशाडि प्रहरणायै नमः प्रहरणायै नमः अंकुशाडि प्रहरणायै नमः अंकुशाडि प्रहरणायै नमः वरदा दिनिषेवितायै नमः दिनिषेवितायै नमः वरदा दिनिषेवितायै नमः वरदा दिनिषेवितायै नमः मुद्गौ धनासक्त चित्तायै नमः चित्तायै नमः मुद्गौ धनासक्त चित्तायै नमः मुद्गौ धनासक्त चित्तायै नमः साकिन्य अम्बा स्वरूपिण्यै नमः स्वरूपिण्यै नमः साकिन्यम्बा स्वरूपिण्यै नमः साकिन्यम्बा स्वरूपिण्यै नमः